नान्यपन्थ विद्यतेयनाय प्रजापतिर्चरगर्भेन्दः अजायमानो बहुधा विजायत तस्य धैर्या प्रजानन्द योनिये परिजिनाम्बरमित्यन्तु वेदसः यो देवाभ्यो आदपदे यो देवानां पुरोहितः पूर्वजेदेवेभ्यो जातः नमो ऋचाय ब्राह्मणे ऋचं ब्राह्मण्येन्द्रः देवाग्रेन्द्रप्रवन्न यस्यैवं ब्राह्मणो विद्यात् तस्य देवासन्मते वेदते लक्ष्मीत्यवृत्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपा प्रहकान्ताय कल्याणमदये नवयेतिनाम् देवैङ्गणनिवासाय श्रीनिवासाय मङ्गलम् सर्वामेव सौन्दर्यसम्पदा सर्वदेवताम् सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम् लक्ष्मे सुरप्रभालोकसुत्राविक्रमसकृते चक्षुषे सर्वलोकानो वेङ्कटेशाय मङ्गलम् सर्वामेव सौन्दर्यसम्पदा सर्वदेवताम् सदा सम्मोहनायास्तु वेङ्कटेशाय मङ्गलम् राजाधिराजाय प्रसन्नतायिने नमो वयं महेश्वराय नमः कामेश्वर महाराजाय नमः ईशान्य सर्वविद्यानाम् ईश्वर सर्वभूतानां